Namaskar and Jai Hind, ladies and gentlemen. Presenting to you the ultimate secret, Shuka Rahasyopanishad. Teaser done, full show now. Whistle blowing, the ultimate secret. Shiva reveals to Shuka Muni, son of Veda Vyasa, during his Upanayanam, the primary requisite for any invocation or puja whatsoever. First, recognizing ourselves as Shiva, nothingness, via conformal mapping of our body parts, that is, Rishyadi Karanganyasa, even for the utmost elevated Advaita Vedanta sadhana, that is, the Chaturveda Mahavakya sadhana. Aum Prajnanam Brahma Tattvamasi Ayamatma Brahma Aham Brahmasmi. Shuka Rahasyopanishad. Atato Rahasyopanishadham Vyakhyasyamaha Devarshyo Brahmanam Sampuja Pranipatya Paprachur Bhagavannasmakam Rahasyopanishadam Bruhiti Sobravit Puravyaso Mahatejah Sarvavedah Taponidhi Pranipatya Shivam Samvam Krutanjaliruvachaha Shri Vedavyasa Uvacha Deva Deva Mahaprajna Ashachedha Drudavrata Shukasya Mama Putrasya Veda Samskara Karmani Brahmopadesha Kalo Yamidanim Samupastitaha Brahmopadesha Kartavyo Bhavatadhya Jagadguro Mayopadište Kaivalye Sakshad Brahmani Shashvate Vihaya Putro Nirvedat Prakasham Yasyati Swayam Shri Vedavyasa Uvacha Yatha Tata Va Bhavatu Shupanayana Karmani Upadhishte Mamasute Brahmani Tvat Prasadataha Sarvagno Bhavatu Kshipram Mama Putro Maheshwara Tava Prasada Sampanno Labin Muktim Chaturvidham Tacchatrutva Vyasa Vachanam Sarvadevarshi Samsadi Upadhishtum Stitaha Shambhuhu Sambho Divyasane Mudha Krutakrutyah Shukastatra Samagatya Subhaktiman Tasmat Pranavam Labdva Punaritya Bravichivam Shri Shuka Uvacha Devadi Deva Sarvagnya Satchidananda Lakshana Umaramana Bhutesha Prasida Karunanidhe Upadhishtam Param Brahma Pranavantargatam Param Tvamasyadi Vakyana Prajnadinam Visheshataha Shrotumichami Tatvena Shadangani Yatakramam Vaktavyani Rahasyani Krupayadya Sadashiva Shri Sadashiva Uvacha Sadhu Sadhu Mahaprajna Shukajnana Nidhe Mune Prashtavyam tu tvaya prushtam Rahasyam Veda Garbhitam Rahasyopanishan Namna Sashadangamihoচ্yate Yasya Vijnanamatrena Mokshah Sakshanna Samshayah Angahinani Vakyani Gururnopadhishet Punaha Sashadanganyupadishet Mahavakyani Krut
सहस्रशः चतुर्णामपि वेदानां यतोपनिषदः शिरः इयं रहस्योपनिषत् ततोपनिषदां शिरः रहस्योपनिषद् ब्रह्म ध्यातं येन विपश्चिता तीर्थैर्मन्त्रैः श्रुतैर्जप्यैस्तस्य किं पुण्यहेतुभिः वाक्यार्थस्य विचारेण यदाप्नोति शरच्चतम् एकवारजपेनैव ऋष्यादिज्ञानतश्च यत् ॐ अस्य श्रीमहावाक्यमहामन्त्रस्य हंस ऋषिः अव्यक्तगायत्री छन्दः परमहंसो देवता हम बीजं सह शक्तिः सोऽहं कीलकं मम परमहंस प्रीत्यर्थ महावाक्यजपे विनियोगः सत्यं ज्ञानमनन्तं ब्रह्म अङ्गुष्ठाभ्यां नमः नित्यानन्दो ब्रह्म तर्जनीभ्यां स्वाहा नित्यानन्दमयं ब्रह्म मध्यमाभ्यां वषट् यो वै भूमा अनामिकाभ्यां हुं यो वै भूमाधिपतिः कनिष्ठिकाभ्यां वषट् एकमेवाद्वितीयं ब्रह्म करतलकरपृष्ठाभ्यां फट् सत्यं ज्ञानमनन्तं ब्रह्म हृदयाय नमः नित्यानन्दो ब्रह्म शिरसे स्वाहा नित्यानन्दमयं ब्रह्म शिखायै वषट् यो वै भूमा कवचाय हुं यो वै भूमाधिपतिः नेत्रत्रयाय वौषट् एकमेवाद्वितीयं ब्रह्म अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानं नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि अत महावाक्यानि चत्वारि यथा ॐ प्रज्ञानं ब्रह्म ॐ अहं ब्रह्मास्मि ॐ तत्त्वमसि ॐ अयमात्मा ब्रह्म तत्त्वमसीत्यभेदवाचकमिदं ये जपन्ति ते शिवसायुज्य मुक्तिभाजो भवन्ति पदमहामन्त्रस्य हंस ऋषिः अव्यक्तगायत्री छन्दा परमहंसो देवता हम बीजं सह शक्तिः सोऽहं कीलकं मम सायुज्यमुक्त्यर्थे जपे विनियोगः तत्पुरुषाय अङ्गुष्ठाभ्यां नमः ईशानाय तर्जनीभ्यां स्वाहा अघोराय मध्यमाभ्यां वषट् सद्योजाताय अनामिकाभ्यां हुं वामदेवाय कनिष्ठिकाभ्यां वषट् पुरुषेशानघोर सद्योजात वामदेवेभ्यो नमः करतलकरपृष्ठाभ्यां फट् एवं हृदयादिन्यासः तत्
तत्पुरुषाय हृदयाय नमः ईशानाय शिरसे स्वाहा अघोराय शिखायै वषट् सद्योजाताय कवचाय हुं वामदेवाय नेत्रत्रयाय वौषट् पुरुषेशानघोर सद्योजातवामदेवेभ्यो नमः अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः ज्ञानं ज्ञेयं ज्ञानगम्यादतीतं शुद्धं बुद्धं मुक्तम् अप्यव्ययं च सत्यं ज्ञानं सच्चिदानन्दस्त्यं ध्यायेदेवं तन्महो राजमानं त्वं पदमहामन्त्रस्य विष्णुर्ऋषिः गायत्री छन्दः परमात्मा देवता ऐं बीजं क्लीं शक्तिः सौः कीलकं मम मुक्त्यर्थे जपे विनियोगः वासुदेवाय अङ्गुष्टाभ्यां नमः संकर्षणाय तर्जनीभ्यां स्वाहा प्रद्युम्नाय मध्यमाभ्यां वषट् अनिरुद्धाय अनामिकाभ्यां हुं वासुदेवाय कनिष्ठिकाभ्यां वषट् वासुदेव संकर्षण प्रद्युम्नानिरुद्धेभ्यः करतलकरपृष्ठाभ्यां फट् एवं हृदयादिन्यासः वासुदेवाय हृदयाय नमः संकर्षणाय शिरसे स्वाहा प्रद्युम्नाय शिखायै वषट् अनिरुद्धाय कवचाय हुं वासुदेवाय नेत्रत्रयाय वौषट् वासुदेव संकर्षण प्रद्युम्नानिरुद्धेभ्यः अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः जीवत्वं सर्वभूतानां सर्वत्राखण्डविग्रहं चित्ताहंकारयन्तारं जीवाख्यं त्वं पदं भजे असि पदमहामन्त्रस्य मन ऋषिः गायत्री छन्दः अर्धनारीश्वरो देवता अव्यक्तादिर्बीजं नरसिंहः शक्तिः परमात्मा कीलकं जीवब्रह्मैक्यार्थे जपे विनियोगः पृथ्वी त्वयनुकाय अङ्गुष्टाभ्यां नमः त्वयनुकाय तर्जनीभ्यां स्वाहा तेजोट्वयनुकाय मध्यमाभ्यां वषट् वायुद्वयनुकाय अनामिकाभ्यां हुं आकाशद्वयनुकाय कनिष्ठिकाभ्यां वषट् पृथिव्यप्तेजो वाय्वाकाशद्वयनुकेभ्यः करतलकरपृष्ठाभ्यां फट् एवं हृदयादिन्यासः पृथिवीत्वयनुकाय हृदयाय नमः त्वयनुकाय शिरसे स्वाहा तेजोट्वयनुकाय शिखायै वषट् वायुद्वयनुकाय कवचाय हुं आकाशद्वयनुकाय नेत्रत्रयाय वौषट् पृथिव्यप्तेजो वाय्वाकाशद्वयनुकेभ्यः अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः जीवो ब्रह्मेति वाक्यार्थं यावदस्ति मनः
स्थितिः ऐक्यं तत्त्वं लये कुर्वन् ध्यायेदसि पदं सदा एवं महावाक्य षडङ्गन्युक्तानि अत रहस्योपनिषद्विभागशो वाक्यार्थश्लोकाः प्रोच्यन्ते येनेक्षते शृणोतीदं जिघ्रति व्याकरोति च स्वाध्वस्वादु विजानाति तत्प्रज्ञानमुदीरितं चतुर्मुखेन्द्रदेवेषु मनुष्याश्वगवादिषु चैतन्यमेकं ब्रह्मातः प्रज्ञानं ब्रह्ममदपि परिपूर्णः परात्मास्मिन् देहे विद्याधिकारिणी बुद्धे साक्षितया स्थित्वा स्फुरन्नहमितीर्यते स्वतः पूर्णः परात्मात्र ब्रह्मशब्देन वर्णितः अस्मीत्यैक्यपरामर्शेण ब्रह्म भवाम्यहम् एकमेवाद्वितीयं सन्नामरूपविवर्जितं सृष्टेः पुराधुनाप्यस्य तादृक्त्वं तदितीर्यते श्रोतुर्देहेन्द्रियातीतं वस्त्वत्र त्वं पदेरितम् एकता ग्राह्यते सीति तदैक्यमनुभूयताम् स्वप्रकाशापरोक्षत्वम् अयमित्युक्तितो मतम् अहङ्कारादिदेहान्तं प्रत्यगात्मेति गीयता दृश्यमानस्य सर्वस्य जगतस्तत्त्वमीर्यते ब्रह्मशब्देन तद्ब्रह्म स्वप्रकाशात्मरूपकम् अनात्म अदृष्टेरविवेक अनिद्रामहं मम स्वप्नगतिं गतोऽहं स्वरूपसूर्येऽभ्युदिते स्फुटोक्ते गुरोर्महावाक्यपदैः प्रबुद्धः वाच्यं लक्ष्यमिति द्विधार्थसरणीवाचस्य हि त्वं पदे वाच्यं भौतिकमिन्द्रियादिरपि यलक्ष्यं त्वमर्थश्च सः वाच्यं तत्पदमीशता कृतम् अतिर्लक्ष्यं तु सच्चित् सुखानन्द ब्रह्म तदर्थ एष च तयोरैक्यं वसीदं पदं त्वमिति तदिति कार्ये कारणे सत्युपादौ द्वितयमितरतैकं सच्चिदानन्दरूपम् उभयवचनहेतुदेशकालौ च हित्वा जगति भवति सोऽयं देवदत्तः यतैकः कार्योपाधिरयं जीवा कारणोपाधिरीश्वरः कार्यकारणतां हित्वा पूर्णबोधोऽवशिष्यते श्रवणं तु गुरोः पूर्वं मननं तदनन्तरं निदिध्यासनमिति पूर्णबोधस्य कारणम् अन्यविद्यापरिज्ञानम् अवश्यं नश्वरं भवेत् ब्रह्मविद्यापरिज्ञानम् ब्रह्मप्राप्तिकरं स्थितम् महावाक्यान्युपदिशेत् स षडङ्गानि देशिकः केवलं न हि वाक्यानि ब्रह्मणो वचनं यथा ईश्वर उवाच एवमुक्त्वा मुनिश्रेष्ठ रहस्योपनिषच्चुका मयापि
तत्रानुनीतेन व्यासेन ब्रह्मवादिना ततो ब्रह्मोपदिष्टं वै सच्चिदानन्दलक्षणं जीवन्मुक्तः सदा ध्यायन् नित्यस्त्वं विहरिष्यसि यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः उपदिष्टः शिवेनेति जगत्तन्मयतां गतः उत्थाय प्रणिपत्येशं त्यक्ताशेषपरिग्रहः परब्रह्मपयोराशौ प्लवन्निव ययौ तदा प्रव्रजन्तं तमालोक्य कृष्णद्वैपायनो मुनिः अनुव्रजन्नाजुहाव पुत्रविश्लेषकातरः प्रतिनेदुस्तदा सर्वे जगत्स्थावरजङ्गमाः तच्छत्रुत्वा सकलाकारं व्यासः सत्यवतीसुतः पुत्रेण सहितः प्रीत्या परानन्दमुपेयिवान् यो रहस्योपनिषदम् अधीते गुर्वनुग्रहात् सर्वपापविनिर्मुक्तः साक्षात् कैवल्यमभूते साक्षात् कैवल्यमश्नुत इत्युपनिषत्।